धर्मज्ञं पूजयामास नारदं मुनिपुङ्गवः ततो गच्छत् स नमसा भरद्वाजेन संकृतः क्रौञ्चयोः क्रीडनं दृष्ट्वा सन्तोषं प्राप्तवान् तत्पक्षिघातिनं व्याधं ज्ञात्वा शापं प्रदत्तवान् ततश्च चिन्तयामास एष श्लोकः शोकार्थज्ञकथं रामः कथं तदा सुरज्यतागतो जगत्स्रष्टा वाल्मीकिमब्रवीत् मुनेरितं त्वया श्लोकं सर्वान् रामकथां कुरु सीतायाश्चैतन्यादि लक्ष्मणस्य महत्त्वं आत्राणां चिन्तनं ज्ञात्वा रामस्य धर्मं कुरु कथानुरागस्य सर्वं सः धर्मज्ञस्य महात्मनः नारदेन मुक्तं हि यद्दृष्टं चित्रं च यलिखत् रामवृत्तान्तं वाल्मीकिर्मुनिपुङ्गवः अद्भुतं रामचरितं चरित्वा महावीर्यं कुशीलवाभ्यां सर्वं सः पाठयामास लेखकः तौ रामपुत्रौ धर्मज्ञौ नात्मा रामायणं योगायामाय विदेशो कुशीलौ जनाः सर्वेऽपि लक्ष्यत्वा सन्तुष्टाश्चाधर्मदा हृदयं प्रशस्तुस्तौ गायमानो कुशीलौ गायमानो मुनिश्रेष्ठौ श्रुत्वा राजवरात्मनः रामो वरवरश्रेष्ठः गायनां इत्युक्त्वा जानकीनाथः मार्जनामृतवाक्यता कुशीलौ च पूजाभौ पूजयामास राघवः आत्मशमकरोत्तौ राजपुत्रौ कुशीलौ रामायणं महाकाव्यं धर्मशीलो महाकविः अयोध्यारामनगरे रघुनाथविलासे राजा दशरथो नाम आलयन्ति स्वतां पुरे रक्षणं दर्शनं सम्यक् तमादेव सन्निधः रामयोषणं सर्वे अष्टविद्यसन्निधाः वसिष्ठाः वेदशास्त्रे सर्वे श्रेष्ठाः सन्तुष्टाश्वाभरं साधु साध्विते सर्वे यत्मया चिन्तितं राजन् ते हसि सूर्यः यागार्थं निरक्षादि पूजाद्रव्याणि चालय सरेवाश्रोत्तरे तीरे यज्ञशालादिकल्पिता इत्युक्त्वा वयं श्रेष्ठाः सिद्धास्ति अग्निश्रोतनां राजा अक्षुत्वा वचनैकस्य भार्यास्य कृष्णचेतसः महासुरसुमन्त्रस्सः राजा नवनभवति मातरं सरकुमारस्य श्रुतवादेव सन्निधः विधानवसुतश्रीमान् ऋषिश्रुतो महाविभो वने विरुद्धो विप्रस्सः अंगदेशस्य राजास्ति रोमभारतकृष्णः अंगदेशो भवत्पुण्यः अनाविष्णुसुदायिनः तदा सर्वे गुरुश्रेष्ठाः राज्ञे वचनमब्रुवन् विश्वश्रीमहादेव इष्टवे महायशः विधानवसुतश्रीमान् पुरुषो नवरञ्जितः विष्णुस्तदा भवद्देशे
पुत्री भद्रा समाजोभ्यां राजन् प्रेषयस्व रामोषधस्येच्छा शुभवान् ऋषिकुङ्गलः तथैव उत्तरवीर्यः Jayalalitha only new devotees can come and line for darshan. अश्वमेधा विश्वासः राजा शतकोपति कारयन् Jayalalitha only people coming for first time darshan come in the line. Who have never met Sri Swamiji. మీరే తీసుకోండి నేను ఇది షర్ట్ వేసుకున్నాను అని పని చేయకూడదు Only devotees meeting Swamiji for the first time in their life. శ్రీమతి అమృతవల్లి ఎంసీఏ